प्रिय दर्शकों नमस्कार। आज 30 अक्टूबर दिन बुधवार को छोटी दिवाली यानी नरक चतुर्दशी है, जिसे रूप चतुर्दशी के नाम से भी जानते हैं। आज के दिन घर के दक्षिण दिशा में और साथ ही साथ घर के मुख्य द्वार पर भी चौमुखा दीपक जलाया जाता है। आप भी अपने घर के सामने ऐसा अवश्य करिए, यानी चौमुखा दीपक अवश्य ही जलाइए। दर्शकों, आज की इस वीडियो में हम आपको समस्त संकटों को काटने एवं उनके निवारण के लिए नरकोत्तारण स्तोत्र का पाठ करने जा रहे हैं। आप भी सायंकाल दीपक जलाने के बाद इस स्तोत्र का पाठ अथवा श्रवण अवश्य ही करिए। तो चलिए हम इसका पाठ शुरू करते हैं। ओम नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच, किं जपन् पुरुषो मोचेत् यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच, शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यसूसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कुटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शंकराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोषि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद् घोरा पाहि मां गरुडध्वज असिपत्रवनास्पाहि शङ्खचक्रगदाधर। कुम्भिपाकान् महादेव पाहि मां शरणागतम्। अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। शुच्यागारादम्बरीषा पाहि मां मधुसूदन। असृक्के शास्तिवाहिन्या वैतराण्या चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामि वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रशः। तिर्यग्योनिततस्यापि भक्तिर्मे तव केशव। अचला स्याद्य यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देव देवेश यथा पाशखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नप सदा मर्त्यः शृण्वन्नप युधिष्ठिरः महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परं पदम्। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मोचेत् यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यशुसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कुटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्त्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद् घोरा पाहि मां गरुडध्वज असिपत्रवनास्पाहि शङ्खचक्रगदाधर। कुम्भिपाकान्महादेव पाहि मां शरणागतम्। अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। शुच्यागारादम्बरीषा पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतराण्या चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामि वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः। तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रशः। तिर्यग्योनि तस्यापि भक्तिर्मे तव केशव। अचला स्याद् यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान्। सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पाशखिलं जगत्। स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव। महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु। यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नप सदा मर्त्यः शृण्वन्नप युधिष्ठिरः। महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं। प्राप्नोति च पठेन्नित्यं तद्विष्णोः परं पदम्। भयकान्तारदुर्गेषु तथा संसारसागरात्। सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मोचेत् यमलोकैकशासनात्। तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन। अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यशुसामरूपिणे। यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते। नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च। नमस्ते स्वमुखायापि कुटस्थायाक्षराय च। अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्त्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे। प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद् घोरा पाहि मां गरुडध्वज। असिपत्रवनास्पाहि शङ्खचक्रगदाधर। कुम्भिपाकान्महादेव पाहि मां शरणागतम्। अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषा पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतराण्या चतुर्भुज। पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः। देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः। तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचैर्यत्र पाट्यन्ते मानुषा देवदारुतः देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामि वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रसः। तिर्यग्योनि तस्यापि भक्तिर्मे तव केशव अचला स्याद् यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पाशखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नप सदा मर्त्यः शृण्वन्नप युधिष्ठिरः महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परं पदम्। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मोचेत् यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यशुसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कुटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्त्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद् घोरा पाहि मां गरुडध्वज असिपत्रवनास्पाहि शङ्खचक्रगदाधर। कुम्भिपाकान् महादेव पाहि मां शरणागतम्। अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषा पाहि मां मधुसूदन। असृक्के शास्तिवाहिन्या वैतराण्या चतुर्भुज। पाहि मां कर्म साक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयश्च खाद्यन्ते यामि वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रसः। तिर्यग्योनि तस्यापि भक्तिर्मे तव केशव। अचला स्याद् यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पाशखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नप सदा मर्त्यः शृण्वन्नप युधिष्ठिरः महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परं पदम्। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मोचेत् यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यशुसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कुटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शंकराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्त्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोषि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद् घोरा पाहि मां गरुडध्वज। असिपत्रवनास्पाहि शङ्खचक्र गदाधर कुम्भिपाकान्महादेव पाहि मां शरणागतम्। अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषा पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतराण्या चतुर्भुज पाहि मां कर्म साक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामि वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रसः। तिर्यग्योनि तस्यापि भक्तिर्मे तव केशव। अचला स्याद् यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पाशखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नप सदा मर्त्यः शृण्वन्नप युधिष्ठिरः महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परं पदम्। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मोचेत् यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यशुसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते नमस्ते सर्वलोकेश महापुरुषः पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कुटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शंकराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्त्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद् घोरा पाहि मां गरुडध्वज असिपत्रवनास्पाहि शङ्खचक्रगदाधर। कुम्भिपाकान्महादेव पाहि मां शरणागतम् अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषा पाहि मां मधुसूदन असृक्केशास्थिवाहिन्या वैतराण्या चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामि वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रसः। तिर्यग्योनि तस्यापि भक्तिर्मे तव केशव अचला स्याद् यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पाशखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिरः महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परं पदम्। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मोचेत् यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यशुसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कुटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शंकराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्त्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे। प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरा पाहि मां गरुडध्वज। असिपत्रवनास्पाहि शङ्खचक्रगदाधर। कुम्भिपाकान्महादेव पाहि मां शरणागतम्। अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषा पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतराण्या चतुर्भुज। पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः। देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः। तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः। देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामि वर्त्मनि मानवाः। महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः। तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रसः। तिर्यग्योनिततस्यापि भक्तिर्मे तव केशव। अचला स्याद् यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान्। सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पाशखिलं जगत्। स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव। महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु। यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिरः। महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं। प्राप्नोति च पठेन्नित्यं तद्विष्णोः परं पदम्। भयकान्तारदुर्गेषु तथा संसारसागरात्। सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं। परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मोचेत् यमलोकैकशासनात्। तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन। अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यशुसामरूपिणे। यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते। नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कुटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्त्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरा पाहि मां गरुडध्वज। असिपत्रवनास्पाहि शङ्खचक्रगदाधर। कुम्भिपाकान्महादेव पाहि मां शरणागतम्। अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषा पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतराण्या चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामि वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रसः। तिर्यग्योनिततस्यापि भक्तिर्मे तव केशव। अचला स्याद् यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पाशखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव। महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु। यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिरः। महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परं पदम्। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मोचेत् यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यशुसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कुटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्त्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद्घोरा पाहि मां गरुडध्वज। असिपत्रवनास्पाहि शङ्खचक्रगदाधर। कुम्भिपाकान्महादेव पाहि मां शरणागतम्। अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषा पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतराण्या चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामि वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रसः। तिर्यग्योनिततस्यापि भक्तिर्मे तव केशव। अचला स्याद् यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पाशखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव। महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु। यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नप सदा मर्त्यः शृण्वन्नप युधिष्ठिरः। महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परं पदम्। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मोचेत् यमलोकैकशासनात् तन्मे कथय तत्त्वेन। भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यशुसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कुटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शंकराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्त्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद् घोरा पाहि मां गरुडध्वज असिपत्रवनास्पाहि शङ्खचक्र गदाधर। कुम्भिपाकान् महादेव पाहि मां शरणागतम्। अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषा पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतराण्या चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामि वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रसः। तिर्यग्योनि तस्यापि भक्तिर्मे तव केशव। अचला स्याद् यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पाशखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु। यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नप सदा मर्त्यः शृण्वन्नप युधिष्ठिरः। महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं प्राप्नोति च पठेन्नित्यं तद्विष्णोः परं पदम्। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं। देवी सरस्वती व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच। किं जपन् पुरुषो मोचेत् यमलोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच। शृणु राजन् महाबाहो धर्मात् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यशुसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्य जगन्नाथ सर्वभूत जगत्पते नमस्ते सर्वलोकेश महापुरुष पूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कुटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शंकराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्त्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः श्रीवत्सधारिणे। बिभ्रत्सरस्वती वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवान्नरकाद् घोरा पाहि मां गरुडध्वज असिपत्रवनास्पाहि शङ्खचक्रगदाधर। कुम्भिपाकान् महादेव पाहि मां शरणागतम्। अविचेह कालसूत्राश्च पाहि मां दुःखनाशन। सूच्यागारादम्बरीषा पाहि मां मधुसूदन। असृक्केशास्थिवाहिन्या वैतराण्या चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल। इच्छुपीडनकर्यन्त्रे पीडयन्त्रे यत्र मानवः देशा तस्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मयायामवल्लितः तद्देशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः देभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयैश्च खाद्यन्ते यामि वर्त्मनि मानवाः महाभयात् प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरका घोरा यमलोके प्रतिष्ठितः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु महस्रशः। तिर्यग्योनिततस्यापि भक्तिर्मे तव केशव। अचला स्याद् यथा कृष्ण तथा कुर्वरप्रद। बहुबाहुरूपादस्त्वं बहुकर्णाक्षिशीर्षवान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतो मुख। नमस्ते देवदेवेश यथा पाशखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मा समुद्धर। कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव। महात्मनः पाहि मां भक्तं वासुदेव नमोऽस्तु ते। इति स्तवन्नरो राजन् सदा नारायणं प्रभु। यमलोकं न पश्ये च नरकं च कुतः पुनः। स्मरन्नप सदा मर्त्यः शृण्वन्नप युधिष्ठिरः। महापातकजर्घोरे मुच्यते सर्वकिल्बिषे। आयुराग्योमैश्वर्यं श्रियं मेधा तथा बलं प्राप्नोति च पठन्नित्यं। तद्विष्णोः परं पदं। भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः तवस्याप्यनुकीर्तिनात्। अन्ये सायुज्यमाप्नोति तद्विष्णोः परं पदम्।